दशमस्कन्धः अथाष्टात्रिंशोऽध्यायः 38th chapter रागं करहरप्रिया। श्रीशुक उवाच अक्रूरोऽपि च तां रात्रिं मतुतुल्या महामतिः उषित्वा रथमास्ताय प्रययौ नन्दगोकुलम् गच्छन् पतिमहाभागो भगवत्यम्बुजे क्षणे भक्तिं परामुपगत एवमेतदचिन्तयत् किं मया चरितं भद्रं किं तप्तं परमं तपः किं वा ताप्यर्हते दत्तं यद्रक्ष्याम्यद्य केशवम् ममेतद्दुर्लभं मन्ये उत्तमश्लोकदर्शनम् विषयात्मनो यथा ब्रह्मकीर्तनं शूद्रजन्मनः मैवं ममादमस्यापि स्यादेव अच्युतदर्शनम् क्रियमाणकालनद्या क्वचित् तरति कश्चन ममाद्या मङ्गलं नष्टं फलवांश्चैव मे भवः यन्नमस्ये भगवतो योगिध्येयाङ्घ्रिपङ्कजं कंसोपदाद्याकृतमेत्यनुग्रहम् रक्ष्ये कृपद्मं प्रहितो मुना हरेः कृतावतारस्य दुरत्ययं तमः पूर्वेतरन्यन्नखमण्डलत्विषा यदर्चितं ब्रह्म भवादिभिः सुरैः श्रियाच देव्या मुनिभिः सात्वदैः गोचारणाय अञ्जलिः जरध्वने यद्गोपिकानां कुचकुङ्कुमाङ्कितं रक्ष्यानुनूनं सुखपोलनासिकं स्मितावलोकारुणकञ्जलोचनं मुखं मुकुन्दस्य गुडालकावृतं प्रदक्षिणं मे प्रचलन्ति वै मृगाः अप्यद्य विष्णोर्मनुजत्वमीयुषा मानावताराय भुवो निजज्जया लावण्यधाम्नो भवितोपलम्भनम् मह्यं ननस्यात् फलमञ्जसादृशः य ईशिताहं रहितोऽप्यसत्सतो स्वतेजसा पापतमोभिधा भ्रमः स्वमाययात्कन् रचितैस्तदीक्षया प्राणाक्षदीभिः सदनेषु अभीयते यस्याखिलानि वहभिः सुमङ्गलैः वाचो विमिश्राग्नकर्णजन्मभिः प्राणन्ति शुम्भन्ति पुनन्ति वै जगत् यास्तद्विरक्ता शवशोभनामताः स चावती न किल सात्वतान्वये स्वसेतुपालामरवर्यशर्मकृत यशो वितन्वन् व्रज आस्तैश्वरो गायन्ति देवाय दशेषमङ्गलम् तं नुद्य नूनं महतां गतिं गुरुं त्रैलोक्यकान्तं दृशिमन्महोत्सवम् रूपं दधानं श्रिय ईप्सितास्पदं रक्ष्ये ममासन्नुषसः सुदर्शनाः अथावरुण्डः सपदीशयो रथात् प्रधानपुंसः चरणं स्वलब्धये धियाहृदं योगिनिरप्यहं ध्रुवं नमस्य आभ्यां च सखीं वनौकसः अप्यङ्घ्रिमूले पतितस्य मे विभुः शिरस्य दास्यं निजहस्तपङ्कजं दत्ता वयं कालभुजङ्गरं घसा प्रोद्वेजितानां शरणै निशामृणाम् दत्ता वयं कालभुजङ्गरं घसा प्रोद्वेजितानां शरणैषिणामृणाम् समर्हणं यत्र निधाय कौशिकः तथा बलिश्चापदगत्प्रियेन्द्रताम् यद्वा विहारे व्रजयोषितां श्रमं स्पर्शेन सौगन्धिकगन्धि अपाम् तत् न मय्युपैष्यति अरिबुद्धिमच्युतः कंसस्य दूतः प्रहितोऽपि विश्वदृक् योऽन्तर्बहिश्चेतस एतदीहितं क्षेत्रज्ञ ईक्षति अमलेन चक्षुषा अप्यङ्घ्रिमूले वहितं कृताञ्जलिं मानीक्षिता स्फितमर्द्रयादृशा सपदि अबध्वस्त समस्त किल्बिषो ओढामुदं भीति विशङ्क ऊचिताया सुहृत्तमं ज्ञातिमनन्य दैवतं योर्भ्या मृगद्भ्या परिरप्स्यते थमाम् आत्मा हि तीर्थीक्रियते तदैव मे बन्धश्च कर्मात्मक उच्छ्वसित्यतः लब्धाङ्गसङ्गं मृणतं कृताञ्जलिं मां वक्ष्यते क्रूरतचेत्युरुश्रवाणाय तदा वयं जन्मभृतो महीनसा नैवादितो योऽधिगमुष्य जन्म तत् न तस्य कश्चिद्दैतः सुकृत्तमो न चाप्रियोद्वेश्य उपेक्ष्य एव वा तथापि भक्तान् भजते यथा तथा सुरद्रुमो यद्वदुपाश्रितोऽर्थदः
किञ्चाग्रजो मावनतं यदुत्तमः स्वयं परिष्वज्य गृहीतमञ्जलो गृहं प्रवेश्य आप्तसमस्तसत्कृतं सम्प्रक्ष्यते कंसकृतं स्वबन्धुषो श्रीशुक उवाच इति सञ्चिन्तयन् कृष्णं श्वपल्कतनयोध्वनि रथेन गोकुलं प्राप्तः सूर्यश्चास्तगिरिं नृप पदानि तस्याखिल लोकपाल किरीटजुष्टामल पादरेणो तदर्श गोष्ठे क्षितिकौतुकानि विलक्षितानि अब्जयवाङ्कुशाद्ये तद्दर्शनाग्लादविवृद्धसम्भ्रमः प्रेम्णा उद्गरो बाष्पुकलाकुलेक्षणः रतादवस्कन्द्य सतीष्वचिष्टत प्रभोः मुनीयङ्घ्रिरजांस्यहो इति तेऽहं मृदामि यानत्तः हित्वा दम्भं भियं शुचम् सन्देशाद्यो हरेर्लिङ्गदर्शनश्रवणादिभिः तदर्श कृष्णं रामं च व्रजे गोदोहनं गतौ पीतनीलाम्बरधरौ शरदं गुरुहेक्षणो किशोरो श्यामणश्वेतौ श्रीनिकेतो बृहद्भुजो सुमुखौ सुन्दरवरो बालद्विरदविक्रमो गजवज्राङ्कुशाम्बोजैः चिन्तितैः अङ्घ्रिभिर्व्रजम् शोभयन्तौ महात्मानो अनुक्रोशस्मिते क्षणौ उदाररुचिरक्रीडौ स्रग्विणौ वनमालिनौ पुण्यगन्धानुयुक्ताङ्गौ स्नातौ विरजवाससौ प्रधानपुरुषौ आद्यो जगद्भेतु जगत्पति अवतीर्णौ जगत्यत्ते स्वांशेन बलकेशवो दिशोऽवितिमिरा राजन्ने कुर्वाणो कृपया स्वया यथा मारकतः शैलः रौप्यश्च कनकाचितो तथा तूर्णमवप्लुत्य सोऽक्रूरः स्नेहविह्वलः पपात शरणोपान्ते दण्डवत् रामकृष्णयोः भगवद्दर्शनाह्लाद बाष्पपर्याकुलेक्षणः पुलकाचिताङ्ग उत्कण्ठ्यात् स्वाख्यानेनाशकन् नृप भगवान् तम् अभिप्रेत्य रताङ्गाङ्कितपाणिना परिवेद्यभ्युपाकृष्य प्रीतः प्रणतवत्सलः सङ्कर्षणश्च प्रणतम् उपभुक्य महामनाय गृहीत्वा पाणिना पाणि अनयत् सानुजो गृहम् पृष्ठात् स्वागतं तस्मै निवेद्य च वरासनं प्रक्षाल्य विधिवत्पादु मधुपर्क अर्हणामहरत् मधुपर्क अर्हणम् आहरत् निवेद्यगां च अतिथये सम्भाव्य श्राद्धमादृतः अन्नं बहुगुणं वेद्यं श्रद्धयोपाहरत् विभुः तस्मै भुक्तवते प्रीत्या रामः परमधर्मविद् मुखवासैर्गन्धमाल्यैः परां प्रीतिं यथात् पुनः पप्रच्छ सत्कृतं नन्दः कथं निरनुग्रहे कंसे जीवति दाशार्हं सौनमाला सौनपाला इवावयः योवदीत् स्वस्वसुस्तोकां पूषन्त्यासु तृप्कुलकलः किं नु स्पित्तत् प्रजानां वः कुशलं विमृशामहे इत्थं सूनतया वाचानन्देन सुसभाजितः अक्रूरः परिपृष्टेन जहु अध्व परिश्रमम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे क्रूरागमनं नाम अष्टात्रिंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।